श्रीगायत्रीमन्त्रम् ॐ भूर्भोस्वः तत्सुर्वतुर्वरेण्यं भर्गो धीवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भोस्वः तत्सुर्वतुर्वरेण्यं भर्गो धीवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भोस्वः तत्सुर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भोस्वः तत्सर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भुवः स्वः तत्सर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भुवः स्वः तत्सर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भुवः स्वः तत्सर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ स्वः तत्सुर्वतुर्वरेण्यं भर्गो देवस्य धीमहि धियो धी यो न प्रचोदयात् ॐ भूर्भोस्वः तत्सुर्वतुर्वरेण्यं देवस्य धीमहि धियो धी यो न प्रचोदयात् ॐ श्रीगायत्रीदेव्य नमः